ॐ नमो मा नीलसरस्वती देविकाय नमो नमः। नीलवाणीं सदा वन्दे नीलाञ्जन चयप्रभां स्त्रियलङ्कार समपेतां व्याघ्रचर्मावृतां कटयुं नागेनां वेष्टितां देवीं फणिहार विधारिणीं फणिमस्तकयोगेन दक्षपादं प्रपञ्चितां वामपादं सवेनार्भ्यो ऋतुलास्य हृदान्विताम् तामसी तरसिं विश्वमोहिनीं घरकामिनीं शिववक्रसभ्रमरां पत्यालीढ प्रदां शुभां चामरीकेशं संस्कार सदा गोलित कुण्डलां नानामणियुतां शीर्षे महापाप विनाशिनीं कोपालं छापि खड्गं च नीलपद्मां सरस्वतीं भावयेत् सर्वसिद्ध्यर्थं नीलवाणीं कपित्वयां भावयेत् सर्वसिद्ध्यर्थं नीलवाणीं कपित्वयाम्।